यि खलु रमन्ते परममोन् अहं धन्यान् मन्ये समधिगतसर्वाभिलषितान् कृष्ण गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽपि अनासक्तं चित्तं भवति बत विष्णो कुरुदयाम् भवत्पादाम्भोज स्मरणरसिको नाम निवहान् अहं घायं गायम् कुचन विवत्स्यामि विजने कृष्णा कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेसौघ प्रशमनदशा नाम कियती न के के लो लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विददते कृष्णा मुनिप्रौढारूढाः जगति खलु गूढात्मगतयो भवत्पादाम्बोस स्मरणविरुजो नारदमुखाः चरन्तीशस्वैरं सततपरिनिर्भात परचित् सदानन्दद्वैता प्रसर परिमग्नाः किमपरम् कृष्णा भवद्भक्तिः भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचो गमवचो पुरुषवचनप्रायमखिलं कृष्णा भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधो धिलन् महानं धाद्वैतं दिशति किमतः प्रार्थ्यमपरं कृष्णा विधूय क्लेशान्मे कुरुचरणयुग्मं द्रुतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ लोके नयनमथते ना पादतुलसी परिघ्राणे घ्राणम् श्रवणमपि ते चारु कृष्णा प्रभूता दिव्यादि प्रसभलिते मामक हृदि त्वदीयं तद्रूपं परमरसचिद्रूपमुदयात् उदं छद्रो माञ्चो कलितबहुहर्षाश्रुनिवहो यथा विस्मर्यासं दुरुपशमपीडा परिभवान् कृष्णा मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनो भवत्स्नेहि सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भू द्वरदगदभारं प्रशमयन् भवद्भक्तो तं सं झटति कुरु मां कंसदमना कृष्णा किमुक्तैर्भूयोभिः तव हि करुणा यावदुदयात् अहं तावद्धेवा प्रहितविविधार्तप्रलपितः पुरक्लुप्ते पादे वरद तव नेष्यामि दिवसान् యథాశక్తి వ్యక్తం నతి నీ నుషేవా విరచయన్ కృష్ణ భక్తిస్వరువర్ణనమో భక్తికై ప్రార్థనా అన మూడవ దశకం సమాప్తం ప్రథమస్కందరిచ్ఛేదం సమాప్తం హరే కృష్ణ